शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। पुनः अधुना विष्णुसहस्रनाम इति विषये वयं कति दिनानि अग्रे चर्चां कुर्मः अहं न जानामि। अद्य आरभ्य विशेषतः चर्चा आरब्धा वर्तते। एवं विष्णुसहस्रनाम्नः विषये जगति जनाः कथं कथं जानन्ति, किं किं जानन्ति इति एकः विषयः। इत्युक्ते विष्णुसहस्रनाम इति नाम श्रुत्वा, ऐसा नाम सुनकर क्या मन में आता है, किं मनसि आगच्छति, अथवा किं किं स्मरणे भवति, क्या क्या स्मरण में आता है विष्णु सहस्र नाम से संबद्ध, एवं एकं चिन्तनीयमस्ति। तदनन्तरं किं चिन्तनीयमस्ति, पुनः विष्णु सहस्र नाम कथं परंपरया आगतम्, कि कैसे कैसे परंपरा से आया है, अथवा के जनाः विष्णु सहस्र नाम ग्रन्थस्य पारायणम् अथवा तस्य अनुगमनं कृतवन्तः, उसके साथ जो चले आ रहे हैं, क्यों आ रहे हैं और कौन-कौन आ रहा है, अथवा केन माध्यमेन वयम् अधुना विष्णुसहस्रनाम इत्युक्ते कथम् अहं विष्णुसहस्रनाम जानामि, पुनः भवतां कृते वदन् अस्मि इत्यपि वक्तव्यमस्ति। तर्हि एतेन स्पष्टता भवति, विष्णुसहस्रनाम कथम् आगतम् इति एकं भवति, पुनः अस्माकं कृते कथं परिचयः अस्ति इति ज्ञायते। पुनः विविधपरम्पराः कथं सन्ति विष्णुसहस्रनाम पठनकाले इत्यपि अवलोकनीयमस्ति, अथवा कथं पठनीयम् इति। तत्र केऽपि नियमाः सन्ति वा इत्यपि द्रष्टव्यम्, एवं परम्परा अस्ति वा, किम् अस्ति इति तु ज्ञातव्यं किल। तर्हि आदौ विष्णुसहस्रनामविषये कथं वयं जानीमः इति तद्विषये चर्चा भवतु। इत्युक्ते जगति सर्वे जनाः कथं जानन्ति, महाभारतस्य एकः भागः अस्ति। कस्मिन् पर्वणि आगच्छति अहं सम्यक् न जानामि। किञ्चित् दृष्ट्वा वक्तुं शक्नोति वा कोऽपि? महाभारते कस्मिन् पर्वणि अस्ति इति? अनन्तरं पश्यामः चेदपि चलति। अस्तु, तत्र महाभारते आगच्छति इति तु सर्वेपि जानन्ति। अहमपि सम्यक् विष्णुसहस्रनाम विषये समग्र अवलोकनं ममापि नास्ति, समग्र अध्ययनं नास्ति। अधुना अध्ययनं कर्तुं वयं सर्वे समवेताः स्मः। तर्हि अध्ययनकाले एकत्रिताः वयं सर्वे एकत्र अध्ययनार्थमेव एकत्रिताः। अत्र कः गुरुः इत्युक्ते तत्र तत्र वेदव्यासः एव साक्षात् तत्र लिखितवान्, स एव गुरुः ग्रन्थरूपेण आगत्य तस्य वचांसि ग्रन्थरूपं स्वीकृत्य अस्मान् बोधयन्ति। किन्तु तावत् पर्याप्तमस्ति वा इति चिन्तयामः चेत् पुनः या परम्परा अस्ति, परम्परा एव गुरुः, परम्परा ही गुरुः है। तर्हि वयं सर्वे अत्र छात्राः भूत्वा वयं पठामः। व्यासः पुनः परम्परायां तत्र बहु किमपि नष्टमपि स्यात्, बहुत सारे नष्ट भी हो सकता है, किन्तु पूर्ण विष्णु सहस्रनाम तु सम्पूर्णरीत्या इत्युक्ते नष्टं न जातम् इत्येव वयं चिन्तयामः। अधुना अत्र अस्ति गूगल मध्ये अनुशासनपर्व इति। अनुशासनपर्व इति कथमः पर्वः, कितना मतलब अन्ते अन्ते आगच्छति वा अथवा आदौ आगच्छति वा? तत्तु न लिखितमहम्, इतोपि अन्वेषणं करणीयम्। आं सत्यम्, केवलं अस्तु। गूगल तत्र मध्ये अस्ति अनुशासनपर्व, ततः परं
किञ्चित् अन्ये वर्षन्स् पद्मपुराण, स्कन्दपुराण, गरुडपुराण मध्ये अपि सन्ति। ओ एते श्लोकाः सन्ति इति पद्मपुराणादिषु आम् खलु। आम्। आम्। तर्हि एवं विष्णुसहस्रनाम इति अस्ति। तर्हि एतत् एवं जनाः जानन्ति सामान्यतया। पुनः विष्णुसहस्रनाम इति किमपि कश्चन धार्मिकग्रन्थः इति मनसि धारणं भवति कश्चन, अथवा प्रतिनित्यं पठनीयः ग्रन्थः। यथा विविधमतीयाः स्वस्व किं धर्मग्रन्थान् पठन्ति, स्वस्वमतग्रन्थान् पठन्ति, तथैव तत्र भारते विष्णुसहस्रनाम पठनम् इत्यादि अस्ति इति धारणमस्ति। पुनः अहं यथा जानामि, बहवः रेकार्डिङ्ग् बहु शृण्वन्ति विष्णुसहस्रनाम्नः। प्रतिनित्यं गृहे रेकार्डिङ्ग् स्थापयन्ति तस्य। शुभम् इति मत्वा तत्र पठन्ति। एवं विष्णुसहस्रनामविषये धारणा अस्ति। बहु तत्र सम्यक् अस्ति। भवन्तः वदन्तु, भवतां कथं परिचयः अस्ति विष्णुसहस्रनाम, यथा बाल्यादारभ्य कथं ज्ञातवन्तः इति विष्णुसहस्रनाम इति विषये। मम तु परिचयः अभवत्, मम पिता प्रतिदिनं वदति स्म। प्रश्नः न जातः वा, किमर्थं पठति इत्यादि? न, अहं तु तत्समये तु किं सः ज्येष्ठाः सर्वदा किमपि मन्त्रं पठति, तदेव तदेव। मम तर्हि पितुः अनन्तरं तद्विषये तत् पठनीयम् इति मनः कदा आगतः, विष्णुसहस्रनाम विषये मम स्वयमपि किमपि कर्तव्यम् इति? इत्युक्ते मम पितुः यदा दिवङ्गतः तत्समये किं मरणसमये तस्य उभयता अनुवर्तनं भवती कृतवती इति तदा आरभ्य तर्हि तत्र उक्तवती। उपविश्य यदा सः तस्य मरणसमयः अभवत्, तत्र कोऽपि उपविश्य विष्णुसहस्रनाम नामम् उच्चैः पठति स्म। तत् मम कृते बहु किं प्रभावम् सामान्यतया अभवत्। शुभम् इति सर्वेषां मनसि वर्तते, किमपि शुभं ददाति इत्येतत् उत्तमधारणा अस्ति समाजे। पुनः एतस्य विषये कोऽपि एवं विरोधः इति न दृश्यते। किमपि मतं भवतु, अद्वैतं भवतु, द्वैतं भवतु, विशिष्टाद्वैतं भवतु, यत्किमपि मतं भवतु, सर्वेपि एतस्य अनुसरणं कुर्वन्ति इति तत्र विशेषः। महाभारतं तु सर्वेपि अनुसरन्ति, महाभारतेपि मतभेदः नास्ति। ये केऽपि विरोधं कुर्वन्ति ते न पठितवन्तः इत्येव निश्चयं। ये पठन्ति ते विरोधं न कुर्वन्ति इत्यपि अस्ति। यतः तत्र बहवः उत्तमाः विषयाः सन्ति। बहवः इत्यपेक्षया सर्वमपि उत्तममेव अस्ति, सर्वमपि मङ्गलमेव अस्ति इति तत्र निश्चयः अस्ति। बहु जनाः तर्हि जनाः जनानां चिन्तनमस्ति खलु, विष्णुसहस्रनाम यदि पठति चेत् अस्माकं कृते अपि बहु सम्यक् अस्ति। सत्यम्। एतस्य पुनः तत्र कदाचित् ज्योतिषे अपि अथवा इत्यादि परिहारकार्यक्रमेषु विष्णुसहस्रनाम पठनम् इति। पुनः तस्य पठनक्रिया कथमस्ति, प्रतिनित्यं वयं भारते अर्थसहिततया पठामः इति तु नास्ति। तर्हि केवलं श्लोकं पठित्वा लाभः अस्ति वा इत्येवं प्रश्नः तत्र भवितुमर्हति जनानां। किन्तु मम तु लाभः जातः इति अहं वदामि। तत्र एवं क्लेशः नास्ति। अ, किन्तु किमर्थम् इत्युक्ते संस्कृतमहं जानामि इति कारणात् लाभः जातः इति एकः विषयः तु अस्ति। किन्तु ये मम पश्यन्तु, अधुना मम गृहे विष्णुसहस्रनाम नाम्नः विषये किञ्चित् प्रीतिः, गौरवं, पुनः तस्य पठनकार्यं कुर्वन्तः सन्ति इति अस्तु। ते अर्थं संस्कृतं न जानीयुः, किन्तु तेषां या श्रद्धा अस्ति सा श्रद्धा अत्रापि आगता, मयि अपि। तर्हि मयि अपि या श्रद्धा आगता, तेन अहं किमपि उत्तमं कर्म कर्तुम् अहं शक्नोमि तेषां कारणात्।
तेषाम् अस्माकं किं गृहे विद्यमानानां कारणात् अथवा अहं संस्कृतं न जानामि चेदपि चिन्ता नास्ति। एतत् एकं शुभं किमपि ग्रन्थः अस्ति चेत् शुभः तत्र शुभं करोति चेत् तर्हि तस्य पठनं भवति चेत् अवश्यं केनापि मार्गेण शुभं भवति इत्येव विचिन्त्य, अथवा अधुना शुभं नास्ति इति न चिन्तनीयम्, अग्रे एतस्य फलं ज्ञायते इति विचिन्त्य पठनीयम् इति पठितवन्तः गृहे। तर्हि शुभं किमपि भवति, जायमानमस्ति इति मत्वा ते पठितवन्तः। तर्हि अधुना अहं पठित्वा अहं लाभं प्राप्नुवन् अस्मि। तर्हि एवं शुभं भवति खलु इत्यपि अस्ति। पुनः संस्कृते यदि वयं पठामः तत्र छन्दः भवति संस्कृते। यथा छन्दः, पुनः अक्षराणां कश्चन किं प्राकृतिकरीत्या कश्चन संयोजनं भवति। तर्हि द्वयमपि अस्ति इति कारणतः छन्दः किं ददाति, एकं मनःशान्तिं ददाति, पुनः एकाग्रतां ददाति। छन्दः नाम रागः भवति खलु। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः इति क्रमशः प्रतिनित्यं यदा वदामः मनःशुद्धिः भवति। मनःशुद्ध्या क्रमशः तत्र एकः छन्दः इति मनःशुद्धिं ददाति। पुनः तत्र संस्कृत अक्षराणि प्राकृतिकरीत्या तत्र निर्मितानि सन्ति। तर्हि अर्थज्ञानं स्वयमेव भवति इति, प्रत्येकस्य शब्दस्य अर्थज्ञानं स्वयमेव भवति यदि श्रद्धया पठामः इति वदन्ति। एवं एतत् सम्यक् इति भासते मह्यं। किमर्थम् इत्युक्ते कदाचित् अहं इत्युक्ते किमपि मन्त्रं वा अथवा विष्णुसहस्रनाम वा यदा एवं पठामि, किमपि अहं बुद्धिपूर्वकतया तस्य अर्थं ज्ञातुं यदा पठामि तदा एव भिन्नः अनुभवः। अर्थं ज्ञातुं न पठामि, श्रद्धया उपविश्य अहम् एतस्य एवं पारायणं करोमि, मनःशुद्धिः तत्र यदा भवति तदा एव भिन्नम् अनुभवः भवति। तर्हि तत्र एवं भेदः स्यात्। तर्हि एतदपि एवमस्ति। पुनः पठनात् पूर्वं मङ्गलश्लोकानि वदन्ति। यथा शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये इति आरभ्य तत्र मङ्गलश्लोकम् उक्त्वा अनन्तरम् अग्रे कति श्लोकाः सन्ति, अग्रे बहवः श्लोकाः सन्ति। प्रतिनित्यं ये पठन्ति ते तु जानन्ति। पुनः करन्यास, अङ्गन्यास, ध्यानश्लोका इत्यादि भवन्ति। करन्यास, अङ्गन्यास इत्यादि एतत् किमस्ति, पठनात् पूर्वम् एषा एका सिद्धता, एका मनस्थितिः। यथा वयं शयनार्थं पूर्वसिद्धतां कुर्मः, पूर्वं किञ्चित् साक्षात् भूमौ न शयनं कुर्मः, तत्र पूर्वं किमपि कटः प्रसारयामः, तस्य उपरि किमपि प्रसारणं कृत्वा यदा शयनं कुर्मः तर्हि निद्रा सम्यक् आगच्छति। तथैव विष्णुसहस्रनाम पठनात् पूर्वं तत्र पूर्वसिद्धताः इति आदौ मङ्गलं किं करोति, एकं मनःशुद्धिं ददाति। पुनः तत्र दैवानुग्रहं ददाति इत्येकः विषयः अस्ति। पुनः तस्य सम्यक् रूपेण अध्ययनं भवितुमर्हति तेन इति एकं। पुनः तस्मात् परं बहु एकश्लोकमङ्गलमपि कर्तुं शक्यते, बहुश्लोकमङ्गलमपि कुर्वन्ति। तर्हि अत्र विष्णुसहस्रनाम आरम्भात् पूर्वं बहुश्लोकमङ्गलम् अस्ति। यथा उदाहरणार्थम् आदौ विघ्नराजस्य वन्दनं। विघ्नराजः नाम विघ्नं यः निवारयति तस्य प्रसन्नवदनम्। अत्र शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् इत्यत्र शुक्ल अम्बरधरं श्वेताम्बरम् अस्ति। तत्र श्वेताम्बरं नाम सात्विकः इति चिन्तनीयम्। सात्विकम् आच्छादनं तस्य उपरि अस्ति इति चिन्तनीयम्। पुनः सात्विकम् आच्छादनं, सत्त्वगुणस्य विषये वयं भगवद्गीतायां पठितवन्तः खलु। सत्त्वं तत्र सत्त्वं प्रकाशकम् इति तत्र पूर्वं रजः
तत्र आच्छादकं तमः तत्र पूर्णतया तत्र तमोगुणस्य सत्त्वगुणस्य रजोगुणस्य च वयं सत्त्वरजस्तमोगुणानां विषये भगवद्गीतायां पठितवन्तः। तत्र सत्त्व अम्बरधरम् इत्युक्ते सात्विकम् एतत् आच्छादनम् अस्ति। तादृशं विष्णुं शशिवर्णं, तत्र शशिवर्णः अस्ति। शशिवर्णः नाम चन्द्रमसः वर्णः अस्ति इत्युक्ते किं कः वर्णः अस्ति? तत्र चन्द्रमसि मृत्तिका या अस्ति सा किञ्चित् भिन्नम् अस्ति, एवं न चिन्तनीयं। यथा चन्द्रमसः वर्णः यत् प्रसन्नतां ददाति, जो वर्ण हमें प्रसन्नता देता है, वो वर्ण तादृशं वर्णं। पुनः चतुर्भुजं, चतुर्भुजात् प्रसन्नवदनं। चतुर्भुजम् इति किमर्थमस्ति इत्यपि अस्माभिः चिन्तनीयम्। अहम् अधिकं न जानामि, यद्यपि अहम् उक्तवान् एव अज्ञानी अस्मि इत्येव। विष्णुसहस्रनाम अथवा एतत् भारतीयग्रन्थान् इत्यादि पठितुम् अधिकं ज्ञानं नास्ति, किन्तु चतुर्भुजं नाम एकैकस्मिन् हस्ते एकैकं गृह्णाति इति वदन्ति खलु। शङ्खचक्र पुनः गदापद्म इत्यपि वदन्ति। शङ्खचक्र गदापद्म इति भवति, अथवा अन्यत् किमपि भवति वा? इत्युक्ते एकैकमपि तत्र एकैकम् अर्थं वदति। एतस्य विषये मह्यम् अधिकम् अध्ययनं नास्ति, किन्तु तत्र गुरवः पृष्टव्याः, गुरूणां समीपे प्रष्टुं शक्यते, बहु तेषां ज्ञानं वर्तते। तर्हि तर्हि चतुर्भुजं प्रसन्नवदनं, सर्वदा वदनमेव ध्यायेत् खलु। यथा दुःखवदनं ध्यानं कुर्मः तर्हि वयमपि दुःखिनः भवामः। तर्हि प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये, सर्वविघ्नानां शान्त्यर्थम् एतत् विष्णोः ध्यानं। पुनः यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनमुपास्महे। विघ्ननिवारणार्थं विश्वक्सेनस्य किम् उपासना तत्र एवं कुर्मः इति। एषः कश्चन भावः अस्ति। पुनः देवतानां विषयेपि वयं तत्र विविधदेवताः किमर्थं भारते इत्यादि विषये चर्चां कृतवन्तः भगवद्गीतायाम्। इत्युक्ते विश्वक्सेनम् इत्युक्ते यथा मह्यं प्रसन्नता एव अपेक्षते सर्वथा। एक ही वस्तु चाहिए मुझे, प्रसन्नता। किन्तु मह्यं जिह्वायाः प्रसन्नता अपेक्षते चेत् वयं भोजनस्य समीपमेव गच्छामः। तत्र हृदयस्य प्रसन्नता अपेक्षते चेत् तदर्थम् अन्यत्र गच्छामः। किमपि नेत्रस्य प्रसन्नता अपेक्षते चेत् नेत्रस्य एवं गच्छामः। इत्युक्ते भेदः तु अत्र अस्ति एव खलु। तथैव शक्तिः एकमेव अस्ति, तत्र मूलशक्तिः परमात्मशक्तिः। परमात्मा एव सर्वं करोति, तत्र एको देवः इत्येव निश्चयः अस्ति। किन्तु विविधदेवताः कथम् इति प्रश्ने सति, तर्हि एकैकस्य शक्तेः कृते एकैकः देवः इति वयम् एकैकस्य लाभम् इति, लाभे भेदः अस्ति चेत् लाभस्य कारणे अपि भेदः। एतद् लाभम् एतत् कारणेन लभ्यते इति। सर्वलाभं प्राप्तुम् इच्छा अस्ति तर्हि किं सर्वदेवतानां देवः देवदेवः इति यः अस्ति तस्य समीपं गन्तव्यम् इति भवति। यदि एकैकः लाभः अपेक्षते, लाभभेदबुद्धिः अस्ति, तर्हि देवभेदबुद्धिः अपि तत्र आगच्छति। तर्हि अधुना विघ्नस्य निवारणम् अपेक्षते अस्माकं। तर्हि विश्वक्सेनम् इति परमात्मनः एव अन्यत् एकं रूपम्। एतत् विष्णुसहस्रनाम्नि अपि आगच्छति एतत् विश्वक्सेन इति शब्दः। पुनः व्यासमपि नमस्कारं कर्तव्यं, तेनैव वयं प्राप्तवन्तः इति। नमो भगवते तस्मै, सः अपि भगवते इत्येव तत्र व्यासायामित तेजसे। अमित तस्य तेजः मितिः नास्ति, लिमिटेड् नास्ति। यु हेव् अनलिमिटेड तेजस् इति एव। तर्हि व्यासः कः इति प्रश्नः आगच्छति। व्यासः इति कश्चन व्यक्ति, यथा अस्माकं सदृशम् एकम् अस्ति वा, अथवा एवमपि एकः सिद्धान्तः अस्ति। बहवः जनाः
सिद्धान्तः इति न वक्तव्यम्, एवमपि एकं मतमस्ति, ऐसा भी एक मत है। किमिति अ, व्यासः इति बहवः जनाः सन्ति, बहवः एकमेव धारा अस्ति इत्येवम्। एक ही धारा है, एक ही जैसा चिंतन है, लेकिन बहुत सारे लोग हैं, उन्होंने लिख कर आया है। यथा बहवः लिखितवन्तः, सर्वेषां चिन्तनम् एकमस्ति इति कारणतः तत् व्यासः इति। तत्र किमपि भवतु वा, वयम् इतिहासम् एकमेकं कणं पश्यामः इति तु शक्यं नास्ति खलु। किन्तु मुख्यतया कश्चन व्यासः इति कश्चन अस्ति, तस्य नाम उच्यते चेत्, यस्य नाम अस्ति चेत् तद्वस्तु भवति इत्येव चिन्तनीयं किमपि। तर्हि व्यासः इति नाम अस्ति, तर्हि कश्चन अस्ति व्यासः इति। तस्य लक्षणं किमस्ति व्यासः इति? तत्र भगवते, तत्र भगवतः कश्चन रूपं, तस्मै व्यासाय अमिततेजसे, यत्र यत्र अमिततेजस् वर्तते तत्र तत्र व्यासः इत्यपि वयं चिन्तयितुं शक्नुमः। तर्हि व्यासायामिततेजसे इत्युक्ते इत्युक्ते, यथा उदाहरणार्थम्, अधुना व्यासः यथा पृथिव्यां कश्चन पूर्वस्मिन् काले आसीत्, तथैव अस्माकं शरीरेऽपि सः भवितुम् अर्हति। यदा अहं व्यासस्य विषये चिन्तनं करोमि, अ, हम्म, तर्हि व्यासस्य विषये अहं कथं जानामि? न अस्तु, एतत् सर्वं अहम् अध्ययनं सम्यक् न कृतवान्, केवलं चिन्तनं कुर्वन् अस्मि, दोषाः भवितुमर्हन्ति। यथा उदाहरणार्थम्, किन्तु अमिता इत्युक्ते किं भवति अमित भवान् जानाति? इत्युक्ते लिमिटेड्, मितम् इत्युक्ते लिमिट्, अमित हा, इत्युक्ते लिमिट्लेस्, तेजसे ओ तत्र तेजः अस्तु। अस्ति इति। हम्म, यथा अस्माकं शरीरेऽपि वयं व्यासं कथम् अवगच्छामः, व्यासः एवमस्ति इति कथं वयं जानीमः, कैसे हम जान सकते हैं? हम्म, किंचित तस्य गुणं वयम् अनुभोक्तुं शक्नुमः, उसका गुण को थोड़ा हम अनुभव कर सकते हैं किंचित। हम्म, यथा व्यासबुद्धिः अथवा व्यासस्य बुद्धिः या वर्तते, सा बुद्धिः किंचित रूपेण अपि अस्माकम् अन्तः भवितुं नार्हति वा? थोड़ा भी नहीं रह सकता है क्या? भवितुम् अर्हति, अतः एव वयमपि महाभारतम् अवगन्तुं शक्नुमः खलु। हम्म, पूर्णतया व्यासबुद्धिः भवितुं नार्हति, किन्तु किञ्चिद् वा भवितुम् अर्हति खलु। तर्हि व्यासः अस्ति, यदि व्यासस्य प्रकाशः अस्माकम् अन्तः अपि अधिकः भवति, तर्हि तदापि ज्ञानं भवति इति। यथा व्यासबुद्धिः अधिकं भवति, तर्हि ज्ञानमपि सम्यक् भवति इति। अस्तु, मनसि यदागतं तद्वदामि। अहं यद्यद् वदामि तत्सर्वं सम्यक् वदामि इति नियमः नास्ति। दोषाः बहवः भवन्ति। तर्हि व्यासाय अमित लिमिट्लेस् तेजः तस्य अस्ति, यस्य प्रसादाद् वक्ष्यामि नारायणकथामिमाम् इत्येवमस्ति। सम्यग् ज्ञायकलापेन महता भारतेन च उपबृंहितवेदाय नमो व्यासाय विष्णवे इति। यथा व्यासः कः इति प्रश्ने सति, यथा व्यासः इति शब्दः अस्ति चेत् सः कः, काल्पनिकः वा अथवा तत्र व्यक्ति वा, एतत् सर्वं न। व्यासः नाम कश्चन पदम् अस्ति, तस्य पदार्थः कः, लक्षणं किं वदन्ति, तस्य पदस्य प्रयोगम ये कुर्वन्ति, उस पद का प्रयोग जो करते हैं, वो उस शब्द का लक्षण क्या कहते हैं, या किस किस संदर्भ में उस शब्द का प्रयोग करते हैं, ये देखना है, एतत् द्रष्टव्यं। तर्हि नमो भगवते एतत् सम्यक् ज्ञाय कलापेन, सम्यक् ज्ञाय, सम्यक ज्ञानम अस्ति, सम्यक ज्ञाय, कोई एक है, अच्छा ज्ञान ज्ञान वाला है, सम्यक ज्ञानम अस्ति कलापेन महता भारतेन च। और कला सम्यक ज्ञाय कलापम नाम अहं सम्यक न जानामि। हाँ? इत्युक्ते सम्यक् ज्ञानेन महाभारतद्वारा उपबृंहितवेदाय, इत्युक्ते महाभारत से वो वेद का तात्पर्य को जो दिखाया है, वो वैसे विष्णु को नमस्कार है, तादृश विष्णोः कृते नमस्कारः, नमो व्यासाय विष्णवे इति। इत्युक्ते एतादृशः कोऽपि न भवति वा? अधुना वेदः अस्ति, महाभारतम् अस्ति, एतत् सर्वमस्ति, एतस्य कर्ता कश्चन अवश्यं भवेयुः एव। तर्हि
यः तत् कृतवान् महाभारतस्य कर्ता, यः वेदां किम् उपबृंहितवेदाय नमो व्यासाय विष्णवे इति। अत्र मम संस्कृतज्ञानं व्याकरणज्ञानम् इत्यादि सम्यक् नास्ति इति कारणतः पदशः सम्यक् रूपेण अहं विवरणं दातुं न शक्नोमि। पुनः एवम् अनन्तरं नारायणस्य विषये एव मङ्गलश्लोकाः बहवः सन्ति। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, तर्हि नरं चैव नरोत्तमं तत्र नमस्कृत्य देवीं सरस्वतीं व्यासं, तत्र देवीं सरस्वतीं पुनः व्यासं नमस्कृत्य ततो जयमुदीरयेत् इत्यादि तत्र जयः प्राप्नुयात् इति एवम् अस्ति। अधुना एवं मङ्गलश्लोकाः बहवः सन्ति। तत्र किं व्यासं वसिष्ठनप्तारम् इति व्यासस्य विषये अ, वसिष्ठनप्तारं शक्तेः पौत्रं व्यासः कः वसिष्ठनप्तारं नप्तारम् इत्युक्ते शब्दः जानन्ति वा? दीपशिखा भगिनी जानाति वा? अ? नप्तारं वसिष्ठनप्तारम् इत्युक्ते वसिष्ठनप्ता। संस्कृतज्ञानं नास्ति, अतः एव पठनीयम् एतत् सर्वं। नप्ता इति शब्दम् अहम् अन्विषन् अस्मि। अहं न प्राप्तवान् नप्तारम् इति शब्दस्य अर्थं। नप्ता कोऽपि न जानाति वा? किन्तु बन्नञ्जे गोविन्दाचार्यस्य बहु भवती श्रुतवती वा? एकवारं श्रुतवती तस्य बहूनि वीडियोस् सन्ति अहं एकैकस्य ज्ञातवान्, अहम् इण्टर्नेट् मध्ये अपि दृष्टवान्। केषां वर्तते, कन्नडभाषायां बहूनामपि अस्ति, हिन्दीभाषायां तावत् न लभ्यते। किन्तु विविधासु भाषासु तत्र विष्णुसहस्रनाम इति विषये बहु चिन्तनमस्ति। तत्र इण्टर्नेट् मध्ये अपि भन्नञ्जे गोविन्दाचार्यः इति कश्चन उत्तम तत्र प्रवचनकारः, उत्तम तत्र अध्ययनं पुनः मध्वसम्प्रदाये सः अस्ति, उत्तम अध्ययनमस्ति, पुनः बहु सम्यक् वदन्ति इत्यपि तत्र अहमपि श्रुतवान् किञ्चित् तेषाम् एकं वचनं सम्यक् अस्ति। किम्? 300 वा शत 300 वीडियोस् सन्ति तत्र केवलं आम्, विष्णुसहस्रनाम चिन्तनं। आम्, वयं मम एवं किमपि मम अत्र चर्चायाम् अस्माकं पक्षतः कोऽपि नूतनं मतम् अत्र मास्तु, अथवा तत्र दोषग्रहणं मास्तु इत्येव अहं चिन्तयामि। दोषाः भवन्ति मम वचनेषु बहवः, श्रोतुं बहवः उत्तमाः अन्ये विद्वांसाः भवितुं भवन्ति अवश्यं, किन्तु चिन्तयितुम् एकः सन्दर्भः अपेक्षते तद्विषये। यथा बहवः विद्वांसाः सन्ति, बहूनि पुस्तकानि सन्ति, बहवः तत्र बहूनि चलच्चित्राणि सन्ति इति भवति, किन्तु चिन्तयितुम् एकः सन्दर्भः आगत्य न उपविशति खलु। तर्हि तदर्थं सहकरोति केवलं, तदर्थं वयं प्रयासं कुर्मः। नमो भगवते तस्मै व्यासायामित तेजसे अग्रे किमस्ति व्यासं वसिष्ठनप्तारं। वसिष्ठस्य व्यासस्य कः सम्बन्धः? अधिकं न जानामि, अस्तु। शक्तेः पौत्रमकल्मषं, शक्तिः इति कश्चन अस्ति। पराशर व्यास शुक गौडपादाचार्य पराशरस्य गुरुः कः अस्ति? श्रीमन् शङ्कर
गुरवे नमः शङ्कराय गुरवे नमः। व्यासस्य अपि कश्चन गुरुः अस्ति गुरुपरम्परायां। तत्र कः अस्ति? शक्तेः शक्तये गुरवे नमः। पराशरः वा? पराशरानन्तरं व्यासः वा? व्यासानन्तरं शुकः, शुकानन्तरम् एवम् आगच्छन्ति परम्परा। पराशर व्यासमुनेस्य आ, पिता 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 अस्ति। तस्य पिता शक्तिः इति। यथा अस्माकं गुरुकुले एवं गुरुपरम्परायाः पठनस्य क्रमः आसीत्। श्रीमन्नारायणाय गुरवे नमः, श्रीशङ्कराय गुरवे नमः, अनन्तरम् अनन्तरम् एवं परम्परा आगच्छति। अनन्तरं अत्र अ, अ, अत्र शङ्करभाष्यमपि लभ्यते भो। लभ्यते। एतस्य विषये अस्ति, किन्तु अ, एतत् कुतः अस्ति शङ्करभाष्यं? यूट्यूब् मध्ये शङ्कराचार्यविषये भाष्यम् अत्र अस्ति। श्रुत्वा वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण इति श्लोकादारभ्य अस्ति। इस श्लोक से शङ्करभाष्ये ततः पूर्वं वशिष्ठमुनिस्य किं वंशे अस्ति वा वेदव्यास अहं सम्यक् न पितामहः? जानामि, अध्ययनं नास्ति, अल्पज्ञानं। भवान् एवं शब्द किं भवन्तः यदि शक्नुवन्ति तर्हि दृष्ट्वा श्वः वदन्तु। कः शब्द भवान् उक्तवान्? वशिष्ठ नप्तारं वसिष्ठनप्तारं व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् इति। हम्म, शुकतातं शुकतातं तपो पराशर आत्मजं शक्तेः पौत्रं, पुनः शुकस्य तातं, शुकस्य पिता अस्ति। यथा पराशर शक्ते अस्माकं गुरुकुले एवं वदन्ति स्म। शक्तये गुरवे नमः, पराशराय गुरवे नमः, व्यासाय गुरवे नमः, शुकाय गुरवे नमः, गौडपादाचार्याय गुरवे नमः, गोविन्दभगवत्पादाय गुरवे नमः, शङ्कराचार्याय गुरवे नमः इति गुरुं परम्परायाः स्मरणं भवति स्म तत्र। सुरेश्वराचार्याय गुरवे आचार्याय गुरवे नमः, शङ्कराचार्य सुरेशाचार्याय गुरवे नमः, एवं तत्र परम्परायाः पठनम् अस्ति। यथा तत्र गुरुपरम्परा कथम् आगतम्, एकैकं नाम अपि तथा संरक्षणं कृत्वा, तेषां महिमानमपि संरक्षणं कृत्वा अविच्छिन्नरीत्या आनीतवन्तः खलु। तत् अविच्छिन्नं नाम मध्ये छेदनं विना। एवम् आसीत् तत्र। पुनः शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो इत्युक्ते व्यासः एव विष्णु, व्यासाय विष्णुरूपाय इत्युक्ते विष्णुरूप व्यासः। अधुना विष्णुं पश्यामः चेत् एषः व्यासः एव अस्ति, विष्णुरूपे अस्ति, विष्णुरूपमे व्यासः। यथा किमर्थं सः एव वेदस्य विभागं कृतवान् खलु, विष्णुः एव साक्षात्। तर्हि विष्णुः एव व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे। पुनः व्यासं पश्यामः चेत् एषः व्यासः अस्ति, सः विष्णुः इति नास्ति, विष्णुः एव व्यासरूपे अस्ति। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। पुनः अग्रे अविकाराय शुद्धाय नित्याय परमात्मने, पुनः सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। एवं विष्णोः लक्षणमुक्त्वा एतादृशविष्णवे नमो नमः, नमस्काराः। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। यस्य स्मरणमात्रेण, केवलं स्मरणं क्रियते चेदपि पर्याप्तं, पूजा इत्यादि नापेक्षते। केवलम् एकवारं स्मरणं विष्णुः एषः एवम् अस्ति, अथवा एवं स्मरणे मनसि एकवारं प्रकाशः भवति चेदपि जन्मसंसारबन्धनात् विमुच्यते। जन्मसंसार इत्युक्ते दुःखस्य यत् बन्धनमस्ति तस्य निवृत्तिः भवति, तस्य तस्मात् निवर्तते। केवलं स्मरणेन स्मरणमात्रेण विमुच्यते नमस्तस्मै तस्मै तादृश, जिसके स्मरण से हम दुख से निवृत्त हो जाते हैं,
वैसे विष्णु को नमस्कार है। तादृशे तत्र यथा तादृश विष्णु इति शब्दस्य इतोपि एकं लक्षणम् एवं चिन्तयन्तु। यथा विष्णुः इति कश्चन मेघानां मध्ये कश्चन भवति, तस्य हस्तपादौ भवति, तस्यापि रागद्वेषाः भवन्ति, सः अपि तस्य मनसि यः इच्छा भवति तदनुगुणं सः वरं ददाति, शापं ददाति इत्येवं न चिन्तनीयम्। कश्चन यस्य स्मरणेन अस्माकं सन्तोषः भवति, अस्माकं जीवने बहुवारं सन्तोषः भवितुम् अर्हति। तत्र किन्तु केवलं तादृशसन्तोषः तद् केवलं विष्णोः एकः अंशः। संपूर्ण दुःखानां निवर्तनं येन भवति, जिसका स्मरण से सारे दुःखों का निवारण होता है, वैसा कोई है, कश्चन अस्ति। तर्हि तादृशे विष्णवे तत्र नमः नमः इति विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे इत्येवं मङ्गलं श्लोकम् उक्त्वा नमः समस्तभूतानामादिभूताय बुभ्रते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। अस्य विवरणं विष्णुसहस्रनाम आरम्भकाले वयं पश्यामः। इत्युक्ते विष्णोः विविधरूपं विविध दिव्यस्वरूपं तत्र चर्चां कुर्वन्ति। अस्तु, समयः अद्य जातः। पुनः एतत् सर्वम् उक्त्वा पूर्वपीठिका भवति। पूर्वपीठिका नाम श्रीवैशम्पायन उवाच इत्यादि रीत्या वैशम्पायन पुनः कस्य कयोः संवादः अस्ति। वैशम्पायनः युधिष्ठिर जनमेजयम् उवाच। जनमेजयं वदति, जनमेजय को कहता है धर्म से विषय, तत्र धर्मराजा भीष्मयोः संवादं कथयति। धर्मराजा भीष्म इन दोनों का संवाद कह रहा है। अनुशासन पर्वणि एतत् सर्वम् अस्ति। पुनः भगवद्गीता भीष्म पर्वणि अस्ति। पुनः एवं वयम् अनुगीता इति विषये चर्चां कर्तुम् आरम्भं कृतवन्तः। तदपि प्रायशः अश्वमेधपर्वणि अस्ति। एवं विविधपर्वसु एवम् अस्ति। तर्हि अग्रे एतत् सर्वं चर्चा भवति। किमर्थं विष्णुसहस्रनाम किमर्थम् आरब्धं, क्यों विष्णुसहस्रनाम कहना पड़ गया भीष्म को, किमर्थं वक्तव्यम् आपतितम् इत्यादि ज्ञायते। अनन्तरं करन्यास अङ्गन्यास पुनः ध्यानश्लोकम् इत्यादि उक्त्वा विष्णुसहस्रनाम आरम्भं कुर्वन्ति। ध्यानश्लोकं किमर्थं, करन्यास अङ्गन्यास इत्यादि किमर्थम् इति यथाशक्ति यथामति अहं वदामि। यथाशक्ति दोषाः भवन्ति चेत् तस्य निवारणं कृत्वा गुणान् एव गृह्णन्तु। दोषाः भवितुमर्हति इत्येव निश्चयेन भवन्तः चिन्तयन्तु। यथा अहं तु सर्वज्ञः नास्मि, पुनः अनुभवी नास्मि, तर्हि दोषाः अवश्यं भवन्ति। केवलं वयं परिचयम् अत्र प्राप्नुमः इति उक्त्वा अद्य विरमामि। निरन्तरम् अहमेव भाषणं करोमि, तदर्थं क्षमां कुर्वन्तु। मध्ये मध्ये वदन्तु, लक्ष्यं न भवति चेत्, एकाग्रता नागच्छति चेत्, भवताम् एकाग्रता नागच्छति चेत् ममैव दोषः इति भवति। अहं सम्यक् न वदामि, ज्ञानं नास्ति अनुभवः नास्ति इति अस्ति। अतः अस्तु वा, किमपि अन्ते एकं निमिषं किमपि वक्तुम् इच्छन्ति चेत् वदन्तु, अहम् अनन्तरं निर्गच्छामि। अस्तु, धन्यवादः। धन्यवादः। धन्यवाद। श्रीकृष्णार्पणमस्तु।